श्रीपञ्चायुधस्तोत्रम्। स्फुरत्सहस्रारसिकादितीव्रं सुदर्शनं भास्करकोटितुल्यं सुरद्विषां प्राणविनाशि विष्णोः चक्रं सदाहं शरणं प्रपद्ये। विष्णोर्मुकोतानिलपूरितस्य यस्वध्वनिर्दानवदर्पहन्ता तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये। हिरण्महीं मेरुसमानसारां कौमोदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराग्रमुष्टां गदां सदाहं शरणं प्रपद्ये। रक्षोऽसुराणां कठिनोगकण्ठां चेदक्षरक्षो निददिग्धसारां तं नन्दकं नाम हरे प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये। यज्ञानिनादश्रवणात् सुराणां चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्याशनिबाणवर्षैः साङ्गं सदाहं शरणं प्रपद्ये। इमं हरें पाञ्चमहायुधानां स्तवं पठेत्यो नुदिनं प्रपादे समस्तदुःखानि भयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति। वने रणे शत्रुजलाग्निमध्ये यदृच्छयापत्सु महाभयेषु इदं पठन् स्तोत्रमानाकुलात्मा सुखी भवेत् तत्कृतसर्वरक्षः। यच्चक्रशङ्खं गदखड्गसाङ्गिनं पीताम्बरं कौस्तुभवत्सलाञ्छितं श्रिये समेतोज्ज्वलशोभिताङ्गं विष्णुं सदाहं शरणं प्रपद्ये। जले रक्षतु वाराः स्थले रक्षतु वामनः आटव्यां नारसिंहश्च सर्वथा पाटु केशवः। इति श्रीपञ्चायुधस्तोत्रम्।